नमस्कार दोस्तों, संस्कृत समाधान चैनल में आपका स्वागत है। मैं सुरेंद्र खेड़ा एक बार फिर आपके सामने उपस्थित हूँ। यूजीसी नेट जेआरएफ असिस्टेंट प्रोफेसर आदि में उपयोगी वेदांत सार का मूल पाठ लेकर के। दोस्तों, वेदांत सार के अंतर्गत जो मुख्य टॉपिक हैं जिससे प्रायः प्रश्न पूछे जाते हैं उन्हीं को इसमें लिया गया है। तो पाठ शुरू करते हैं। अथ वेदांत सारः सदानंद कृतः वेदांत सारः। मंगलाचरण। अखंडं सच्चिदानंदम् अवांग मनस गोचरम् आत्मानम् अखिलाधारम् आश्रये अभीष्ट सिद्धये। अर्थतो अपि अद्वयानन्दान् अतीतद्वैत भानतः गुरून् आराध्य वेदान्तसारं वक्ष्ये यथामति। वेदान्तो नाम उपनिषत् प्रमाणं तदोपकारीणि शारीरक सूत्रादीनि च। तत्र अनुबन्धो नाम अधिकारी विषय संबंध प्रयोजनानि। अधिकारी तु विधिवत अधीत वेद वेदांगत्वेन आपाततो अधिगता अखिल वेदार्थो अस्मिन् जन्मनि जन्मान्तरे वा काम निषिद्ध वर्जन पुरस्सरम नित्य नैमित्तिक प्रायश्चित्तो उपासना अनुष्ठानेन निर्गत निखिल कल्मषतया नितांत निर्मल स्वांतः साधन चतुष्टय संपन्नः प्रमाता। काम्यानि स्वर्गादिष्ट साधनानि ज्योतिष्ठामादीनि निषिद्धानि नरकादि अनिष्ट साधनानि ब्रह्मणाहननादीनि नित्यानि अकरणे प्रत्यवाय साधनानि संध्यावन्दनादीनि नैमित्तिकानि पुत्रजन्माद्य अनुबन्धीनि जातेष्ट्यादीनि प्रायश्चित्तानि पापक्षय साधनानि चान्द्रायणादीनि उपासनानि सगुण ब्रह्म विषय मानस व्यापार रूपाणि शाण्डिल्य विद्यादीनि। एतेषां नित्यादीनां बुद्धि शुद्धि परम प्रयोजनम्। उपासनानां तु चित्त एकाग्र्यं नित्य नैमित्तिक प्रायश्चित्तोपासनानां तु आवान्तरफलं पितृलोक सत्यलोक प्राप्तिः। साधनानि नित्य अनित्य वस्तु विवेक इह मुत्रार्थ फल भोग विराग समाधि षट्क संपत्ति मुमुक्षुत्वानि। नित्य अनित्य वस्तु विवेकस्तावद् ब्रह्मैव नित्यम् वस्तु ततो अन्यद अखिलम् अनित्यम् इति विवेचनम्। ऐहिकानां स्रक्चन्दन वनितादि विषय भोगानां कर्मजन्यतया नित्यत्व वदामुष्मिकानामप्य अमृतादि विषय भोगानाम् अनित्यतया तेभ्यो नितरां विरत इह मुत्रार्थ फल भोग विरागः। क्षमादयस्तु शमदम उपरति तितिक्षा समाधान श्रद्धाख्याः समस्तावत् श्रवणादि व्यतिरिक्त विषयेभ्यो मनसो निग्रहः। दमो बाह्य इंद्रियाणां तदव्यतिरिक्त विषयेभ्यो निवर्तनम्। निवर्तितानामेतेषां तदव्यतिरिक्त विषयेभ्यः उपरमणम् उपरति अथवा विहितानां कर्मणां विधिना परित्यागः। तितिक्षा शीत उष्ण द्वन्द्व सहिष्णुता निगृहीतस्य मनसः श्रवणादौ तदनुगुण विषये च समाधि समाधानम्। गुरु उपदिष्ट वेदांत वाक्येषु विश्वासः श्रद्धा मोक्षुत्वं मोक्षेच्छा विषयो जीव ब्रह्मैक्यम् शुद्ध चैतन्यं प्रमेयम्। तत्रैव वेदान्तानां तात्पर्यात् संबन्धस्तु
तदैक्यप्रमेयस्य तत्प्रतिपादकोपनिषत्प्रमाणस्य च बोध्यबोधकभावः। प्रयोजनं तु तदैक्यप्रमेयगता जाननिवृत्तिः स्वस्वरूपानन्दावाप्तिश्च। असर्पभूतायां रज्जौ सर्पारोपवद्वस्तून्यवस्त्वारोपो अध्यारोपः। वस्तु सच्चिदानन्दान् अनन्ताद्वयं ब्रह्म अज्ञानादि सकल जडसमूहो अवस्तुः। अज्ञानं तु सदसदभ्याम् अनिर्वचनीयं त्रिगुणात्मकं ज्ञानविरोधी भावरूपं यद्किञ्चिद् इति वदन्ति अहमज्ञः इत्याद्य अनुभवात्। इदम् अज्ञानं समष्टि व्यष्टि अभिप्रायेण एकम् अनेकमिति च व्यवह्रियते। तथा हि यथा वृक्षाणां समष्टि अभिप्रायेण वनम् इति एकत्वव्यपदेशो, यथा वा जलानां समष्टि अभिप्रायेण जलाशय इति, तथा नानात्वेन प्रतिभासमानानाम् जीवगता ज्ञानानां समष्टि अभिप्रायेण तदेकत्वोपदेशः। यं समष्टि उत्कृष्टोपाधितया विशुद्धसत्त्वप्रधाना। एतद् उपहितं चैतन्यं सर्वज्ञत्व सर्वेश्वरत्व सर्वनियन्त्रित्वादि गुणकं व्यक्तम् अन्तर्यामी जगत्कारण ईश्वरम् इति च विपदिश्यते। सकलज्ञान अवभासकत्वात् ईश्वरस्य इयं समष्टि अखिलकारणत्वात् कारणशरीरम् आनन्दं प्रचुरत्वात् कोशवदाच्छकादत्वात् च आनन्दमय कोशः सर्वोपरमत्वात् सुसुप्तिरत एव स्थूल सूक्ष्म प्रपञ्चलय स्थानम् इति च उच्यते। यथा वनस्य व्यष्टि अभिप्रायेण वृक्षाः इति अनेकत्वव्यपदेशो, यथा वा जलाशयस्य व्यष्टि अभिप्रायेण जलानीति, तथा ज्ञानस्य व्यष्टि अभिप्रायेण तदनेकत्वव्यपदेशाः। इयं व्यष्टिर्निकृष्टोपाधितया मलिनसत्त्वप्रधाना। एतदुपहितं चैतन्यम् अल्पज्ञत्व अनीश्वरत्वादिगुणकं प्राज्ञम् इति उच्यते। एकज्ञान अवभासकत्वात् अस्य प्राजत्वम् अस्पष्टोपाधितया अनतिप्रकाशकत्वात् अस्य आनन्दमयकोशः सर्वोपरमत्वात् सुषुप्तिरत एव स्थूल सूक्ष्म प्रपञ्चलय स्थानम् इति च उच्यते। वनवृक्ष तद अवच्छिन्न आकाशयोर्जलाशय जल तदगत प्रतिबिंब आकाशयोर आधार वाधार भूतानुपहित आकाशबदनयोर अज्ञान तदुपहितं चैतन्ययोः आधारभूतं यद अनुपहितं चैतन्यं तत्तुरीयम् इति उच्यते। अस्य अज्ञानस्य आवरणविक्षेपनामकम् अस्ति शक्तिद्वयम्। आवरणशक्तिस्तावत् अल्पोऽपि मेघो अनेकयोजनायतम आदित्यमण्डल अवलोकयित्री नयनपथविधायकतया यथाच्छादयतीव तथा ज्ञानं परिच्छिन्नम् अपि आत्मानं परिच्छिन्नमपि असाधारणम् अवलोकयित्री बुद्धिविधायकतया छादयतीव तादृशं सामर्थ्यम्। अनये आवरणशक्त्याः वच्छिन्नस्यात्मनः कर्तृत्व भोक्तृत्व सुख दुख मोहात्मक तुच्छ संसार भावनापि संभाव्यते। यथा स्वज्ञानावृतायां रज्ज्वाम सर्पत्व संभावना। विक्षेपशक्तिस्तु यथा रज्ज्वाजानं स्वावृत्तरज्जौ स्वशक्त्या सर्पादिकम् उद्भावयति। एवम् अज्ञानमपि स्वावृतात्मनि
विक्षेपशक्त्या आकाशादिप्रपञ्चादिम् उद्भावयति। तादृशं सामर्थ्यं शक्तिवदद्वय अज्ञानोपहितं चैतन्यं सुप्रधानतया निमित्तं सोपाधिप्रधानतयो उपादानं च भवति। यथा लूता तन्तुकार्यं प्रति सुप्रधानतया निमित्तं स्वशरीर प्रधानतयो उपादानं च भवति। तमः प्रधान विक्षेपशक्तिमद अज्ञानो उपहित चैतन्याद् आकाशः, आकाशाद् वायुः, वायोः अग्निः, अग्नेः आपः, अदभ्यः पृथ्वी च उत्पद्यते। तेषु जाड्याधिक्यदर्शनात् तमः प्राधान्यं तत्कारणस्य। तदानीं तत्त्वरजस्तमांसि कारणगुणप्रक्रमेण तेष्वाकादिषु उत्पद्यन्ते। एतान्येव सूक्ष्मभूतानि तन्मात्राणि अपञ्चीकृतानि च उच्यन्ते। एतेभ्यः सूक्ष्मशरीराणि स्थूलभूतानि च उत्पद्यन्ते। सूक्ष्मशरीराणि 17 अवयवानि लिङ्गशरीराणि। अवयवास्तु ज्ञानेन्द्रियपञ्चकं, बुद्धिमनसि कर्मेन्द्रियपञ्चकं, वायुपञ्चकं च इति। ज्ञानेन्द्रियाणि चक्षुश्रोत्रघ्राणरसनत्वगाख्यानि। एतानि आकाशादीनां सात्विकांशेभ्यो व्यस्तेभ्यः पृथक् पृथक् क्रमेणोपद्यन्ते। बुद्धिर्नाम निश्चयात्मिका अन्तःकरणवृत्तिः, मनो नाम संकल्पविकल्पात्मिका अन्तःकरणवृत्तिः। अनयोरेव चित्त अहङ्कारयोरन्तर्भावः। एते पुनराकाशादिगत सात्विकांशेभ्यो मिलितेभ्यः उत्पद्यन्ते। एतेषां प्रकाशमकत्वात् सात्विकांशकार्यत्वं यं बुद्धिर्ज्ञानेन्द्रियैः सहिता विज्ञानमयकोशो भवति। अयं कर्तृत्वभोक्तृत्वसुखित्वाद्य अभिमानेन इह लोकपरलोकगामी व्यवहारिको जीव इति उच्यते। मनस्तु ज्ञानेन्द्रियैः सहितं सन्मनोमयकोशो भवति। कर्मेन्द्रियाणि वाक्पाणिपादोपस्थानि एतानि पुनराकाशादीनां रञ्जो अंशेभ्यो व्यस्तेभ्यः पृथक् पृथक् क्रमेणोत्पद्यन्ते। वायवः प्राण अपान व्यान उदान समानाः। प्राणो नाम प्रागमनवान् नासाग्रस्थानवर्ती। अपानो नाम अर्वागमनवान् पायवादिस्थानवर्ती। व्यानो नाम विश्वगमनवान् अखिल शरीरवर्ती। उदानो नाम कंठस्थानीय ऊर्ध्वगमनवान् उत्क्रमणवायुः। समानो नाम शरीरमध्यगताशितपीतान्नादिसमीकरणकराः। केचित्तु नागकूर्मकृकरदेवदत्त धनञ्जयाख्याः पञ्चान्ये वायवः सन्तीति वदन्ति। तत्र नागः उद्गीरणकरः, कूर्मा उन्मीलनकरः, कृकलः क्षुत्करः, देवदत्तो जृम्भणकरः, धनञ्जयः पोषणकरः। एतेषां प्राणादिष्वन्तरभावात् प्राणादयः पञ्चैवेति केचित्। एतत्प्राणादिपञ्चकम् आकाशादिगतरञ्जो अंशेभ्यो मिलितेभ्यः उत्पद्यते। इदं प्राणादिपञ्चकं कर्मेन्द्रियसहितं तन्प्राणमयकोशो भवति। अस्य क्रियात्मकत्वेन रञ्जो अंशकार्यत्वम्। एतेषु कोशेषु मध्ये विज्ञानमयकोशो, विज्ञानमयो ज्ञानशक्तिमान कर्तृरूपाः, मनोमय इच्छाशक्तिमान करणरूपाः, प्राणमयः क्रियाशक्तिमान कार्यरूपाः। योगत्वादेव एतेषां विभाग इति वर्णयन्ति। एतत्कोशत्रयं मिलितं सत्सूक्ष्मशरीरम् इति उच्यते। सूक्ष्मशरीरसमष्टि उपहितं चैतन्यं सूत्रात्मा हिरण्यगर्भ प्राण इति उच्यते। स्वप्नावस्था
सूक्ष्मशरीरव्यष्टि उपहितं चैतन्यं तेजसो भवति स्वप्नावस्था द्विधा विधाय च एकैकं चतुर्धा प्रथमं पुनः स्वस्वद्वितीयांशैर्योजनात् पञ्च पञ्चते एतेभ्यः पञ्चीकृतेभ्यो भूतेभ्यो भूर्भुवः स्वः महाजनः तपः सत्यम् इत्येतन्नामकानां लोकानाम् उपरि उपरि विद्यमानानाम् अतल वितल सुतल रसातल महातल पाताल तलातल नामकानाम् अधो अधो विद्यमानानां लोकानां ब्रह्माण्डस्य तद अन्तर्वर्ती चतुर्विधस्य स्थूल शरीराणां तद उचित अन्नपानादीनां च उत्पत्तिर्भवति। चतुर्विध शरीराणि तु जरायुज अंडज उद्भिज स्वेदजाख्यानि जरायुजानि जरायुभ्यो जातानि मनुष्यपशवादीनि अंडजानि अंडेभ्यो जातानि पक्षिपन्नगादीनि उद्भिज्जानि भूमिम् उद्भिद्य जातानि तृणवृक्षादीनि स्वेदजानि स्वेदेभ्यो जातानि यूकामशकादीनि स्थूल शरीर समष्टि उपहितं चैतन्यं वैश्वानरो विराड इति उच्यते जागृत अवस्था। स्थूल शरीर व्यष्टि उपहितं चैतन्यं विश्व इति उच्यते जागृत अवस्था। अपवादो नाम रज्जुः विवर्तस्य सर्पस्य रज्जुमात्रत्व वस्तु विवर्तस्य वस्तुनः अज्ञानादेह प्रपञ्चस्य वस्तुमात्रत्ववत् सतत्वतो अन्यथा प्रथा विकारः इति उदीरताः अतत्वतो अन्यथा प्रथा विवर्त इति उदीरितः। इदं तत्त्वमसीति महावाक्यं सम्बन्धत्रयेण अखण्डार्थबोधकं भवति। सम्बन्धत्रयं नाम पदयोः समानाधिकरण्यं पदार्थयोरविशेषणविशेष्यभावाः प्रत्यगात्मलक्षणयोरलक्ष्यलक्षणभावश्चेति भागलक्षणा जहद अजहद लक्षणा वा। अहं ब्रह्मास्मीति अनुभववाक्यार्थाः श्रवणं नाम षड्विधलिङ्गैः अशेषवेदान्तानाम् अद्वितीये वस्तूनि तात्पर्यावधारणम्। लिङ्गानि तु उपक्रम उपसंहार अभ्यास अपूर्वता फलार्थवादोपपत्त्याख्यानि। तत्र प्रकरण प्रतिपाद्यस्यार्थस्य तदात्ययोरुपपादनम् उपक्रमोपसंहारौ प्रकरण प्रतिपाद्यस्य वस्तुनस्तन्मध्ये पौनः पुण्येन प्रतिपादनम् अभ्यासः। प्रकरण प्रतिपादस्य अद्वितीय वस्तुनो मानान्तराविषयीकरणम् अपूर्वता। फलं तु प्रकरण प्रतिपाद्यस्य आत्मज्ञानस्य तद अनुष्ठानस्य वा तत्र तत्र श्रूयमाणं प्रयोजनम्। प्रकरण प्रतिपाद्यस्य तत्र तत्र प्रशंसनम् अर्थवादः। प्रकरण प्रतिपद्यार्थ साधने तत्र तत्र श्रूयमाणा युक्तिः उपपत्तिः। मननं तु श्रुतस्या अद्वितीय वस्तुनोः वेदान्त अनुगण युक्तिभिः अनवरतनम् अनुचिन्तनम्। विजातीय देहादि प्रत्ययरहिता अद्वितीय वस्तु सजातीय प्रत्यय प्रवाहो निधिध्यासनम्। समाधि द्विविधाः सविकल्पको निर्विकल्पकश्चेति। तत्र सविकल्पको नाम ज्ञातृज्ञानादि विकल्पलयानपेक्षया द्वितीय वस्तूनि तदाकाराकारितया चित्रवृत्ते अवस्थानम्। तदा मृन्मयगजादिभानेऽपि मृद्भानवद्वैतभाने अद्वैतं वस्तु भासते। निर्विकल्पकस्तु ज्ञातृज्ञानादिविकल्पलयानपेक्षया अद्वितीय वस्तूनि तदाकाराकारितायाश्चित्तवृत्ते अतितराम एकी भावेन अवस्थानम्। तदा तु जलाकाराकारित लवणा नवभासेन
जलमात्रभासवदद्वितीयवस्त्वाकाराकारितचित्तवृत्त्यनवभासेन अद्वितीयवस्तुमात्रावभासते। अस्य अङ्गानि यम नियम आसन प्राणायाम प्रत्याहार धारणा ध्यान समाधयः। तत्र अहिंसा सत्यस्तेय ब्रह्मचर्य परिग्राह यमाः, शौच संतोषस्तप स्वाध्याय ईश्वर प्रणधानानि नियमाः, करचरणादि संस्थान विशेष लक्षणानि, पद्म स्वस्तिकादीनि आसनानि, रेचक पूरक कुंभक लक्षणाः, प्राणनिग्रहोपायाः प्राणायामाः, इन्द्रियाणां स्वस्वविषयेभ्यः प्रत्याहरणं प्रत्याहारः। अद्वितीयवस्तूनि अंतर इंद्रिय धारणं धारणा, अद्वितीयवस्तूनि विच्छिद्य विच्छिद्य अंतर इंद्रिय प्रवृत्ति प्रवाहो ध्यानम्। समाधिस्तुक्त सविकल्पक एव अस्य अंगिनो निर्विकल्पकस्य लय विक्षेप कषाय रसास्वादलक्षणश्चत्वारो विघ्नाः संभवन्ति। लयस्तावत् अखण्डवस्तु अवलम्बनेन चित्तवृत्तेः निद्रा, अखण्डवस्तु अवलम्बनेन चित्तवृत्ते अन्या अवलम्बनं विक्षेपः। लय विक्षेपाभावेऽपि चित्तवृत्तेः रागादिवासनयाः स्तब्धीभावात् अखण्डवस्तु अवलम्बनं कषाय। अखण्डवस्तु अवलम्बनेनापि चित्तवृत्तेः सविकल्पकानन्दा आस्वादनं रसस्वादाः। समाध्य आरम्भ समये सविकल्पकानन्दा आस्वादनं वा। जीवन्मुक्तो नाम स्वस्वरूप अखण्ड ब्रह्म ज्ञानेन तद्ज्ञान बाधन द्वारा स्वरूपाखण्ड ब्राह्मणी साक्षात्कृते ज्ञान तत्कार्य सिंचित कर्म संशय विपर्यादीनामपि बाधितत्वात् अखिल बन्धरहिता ब्रह्मनिष्ठाः। विद्यते हृदय ग्रन्थिश्च छिद्यन्ते सर्वसंशयाः, क्षीयन्ते चास्य कर्माणि तस्मिन् दृष्टे परावरे इति वेदांत सारः। इस प्रकार से ये वेदांत सार का मूल पाठ आपके सामने प्रस्तुत है। यदि हमारा वीडियो आपके लिए उपयोगी हो तो कृपया चैनल की सब्सक्राइब करें, शेयर करें। धन्यवाद।